येनाक्षरसमां नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ शब्दानुशासनम् अथ माहेश्वराणि सूत्राणि अ इ उण् ऋलृक् ए ओङ् ऐ औच् हयवरट् लण् ञमङणनम् झभञ् घढधश् जबगडदश् ख फ छ ठ थ चट तव् कपय् शषसर् हल् इति माहेश्वराणि सूत्राणि। सर्वेभ्यः नमस्कारः। मम नाम अनिरुद्धः। अद्य अहम् अष्टाध्यायी सूत्रपाठस्य प्रथमाध्यायं वदामि। अथ अष्टाध्यायी सूत्रपाठः। अथ प्रथमोऽध्यायः। प्रथमः पादः। वृद्धिरादैच अदेङ्गुणः। इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीधीवे वीटां हलोऽनन्तराः संयोगः। मुखनासिका वचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम्। अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उञः ऊ ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप् आद्यन्तवदेकस्मिन् तरप्तमपौघः बहुगुणवतुडति संख्या श्नान्ताषट डति च क्तक्तवतु निष्ठा सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषाजसि प्रथमचरमतयाल्पार्थकतिपयने माश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायां स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः स्वरादिनिपातमव्ययम् तद्धितश्च सर्वविभक्तिः कृन्मेजन्तः त्वातो सुन्कसुनः अव्ययीभावश्च शि सर्वनामस्थानं सुडनपुंसकस्य न वेति विभाषा इज्जनः सम्प्रसारणम् आद्यन्तौ टकितौ मिदचोऽन्त्यात् परः एच इघ्रस्वादेशे षष्ठी स्थाने योगा स्थानेऽन्तरतमः उरण्ड्रपरः अलोऽन्त्यस्य ङिच्च आदेः परस्य अनेकाल्षित्सर्वस्य स्थानिवदादेशो नल्विधौ अचः परस्मिन् पूर्वविधौ न पदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु द्विर्वचनेछि अदर्शनल्लोपः प्रत्ययस्य लुक्ष्लुलुपः प्रत्ययलोपे प्रत्ययलक्षणं न लुमताङ्गस्य अचोन्त्यादिटि अलोन्त्यात् पूर्व उपधा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य स्वं रूपं शब्दस्याशब्दसंज्ञा अणुदित्सवर्णस्य च प्रत्ययः तपस्तत्कालस्य आदिरन्त्येन सहेता येन विधिस्तदन्तस्य वृद्धिर्यस्याचामादिस्तद्वृद्धं त्यदादीनि च एङ् प्राचान् देशे इति पाणिनीयसूत्रपाठे प्रथमाध्यायस्य प्रथमः पादः। अथ द्वितीयः पादः।
गाङ्कुटादिभ्यो ण्यणङित विज इट विभाषोर्णोः सार्वधातुकमपित असंयोगाल्लिट्कित इन्धि भवतिभ्याञ्च मृडमृदगुधकुशक्लिशावदवसः त्वा रुदविदमुषग्रहिस्वपिप्रच्छः संश्च इकोझल् हलन्ताच्च लिङ्सि चावात्मनेपदेषु उश्च वागमः हनस्सि च यमो गन्धने विभाषोपयमने स्थाघ्वोरिच्च नक्त्वा सेट् निष्ठाशीङ्क्ष्विदिमिदिक्ष्विदिधृषः वृषस्तितिक्षायाम् उदुपधाद्भावादिकर्मणोरन्यतरस्यां पूङः त्वा च नोपधात्थफान्ताद्वा वञ्चिलुञ्चिरतश्च तृषिमृषि कृषेः काश्यपस्य रलोव्युपधाद्धलादेः संश्च ऊकालोध्रस्वदीर्घप्लुतः अचश्च उच्चैरुदात्तः नीचैरनुदात्तः समाहारस्वरितः तस्यादित उदात्तमर्धः ह्रस्वम् एकश्रुतिदूरात् सम्बुद्धौ यज्ञकर्मण्यजपन्योऽङ्खसामसु उच्चैस्तरां वावषट्कारः विभाषा छन्दसि न सुब्रह्मण्यायां स्वरितस्य तूदात्तः देवब्रह्मणोरनुदात्तः स्वरितात् संहितायामनुदात्तानाम् उदात्तस्वरितपरस्य सन्नतरः अपृक्त एकाल्प्रत्ययः तत्पुरुषः समानाधिकरणः कर्मधारयः प्रथमानिर्दिष्टं समास उपसर्जनम् एकविभक्ति चापूर्वनिपाते अर्थवदधातुरप्रत्ययः प्रातिपदिकं कृत्तद्धितसमासाश्च ह्रस्वो नपुंसके प्रातिपदिकस्य गोस्त्रियोरुपसर्जनस्य लुक्तद्धितलुकि इद्गोण्याः लुपियुक्तवद्व्यक्तिवचने विशेषणानां चाजातेः तदशिष्यं संज्ञाप्रमाणत्वात् लुब्योगाप्रख्यानात् योगप्रमाणे च तदभावे दर्शनं स्यात् प्रधानप्रत्ययार्थवचनमर्थस्यान्यप्रमाणत्वात् कालोपसर्जने च तुल्यं जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् अस्मदोद्वयोश्च फल्गुनी प्रोष्ठपदानाञ्च नक्षत्रे छन्दसि पुनर्वस्वोरेकवचनं विशाखयोश्च तृष्यपुनर्वस्वोर्नक्षत्रद्वन्द्वे बहुवचनस्य द्विवचनं नित्यं सरूपाणामेकशेष एकविभक्तौ वृद्धो यूनातल्लक्षणश्चेदेव विशेषः स्त्रीपुंवच्च पुमान् स्त्रिया भ्रातृपुत्रौ स्वसृदुहितृभ्यां नपुंसकमनपुंसकेनैकवच्चास्यान्यतरस्यां पिता मात्रा श्वशुरश्वश्रवा त्यदादीनि सर्वैर्नित्यं ग्राम्यपशुसङ्घेष्वतरुणेषु स्त्री इति पाणिनीयसूत्रपाठे प्रथमाध्यायस्य द्वितीयः पादः। अथ तृतीयः पादः भूवादयो धातवः उपदेशे जनुनासिक इत हलन्त्यं न विभक्तौ तु स्माः आदिर्निटुडवः शः प्रत्ययस्य छुटु लशक्वतद्धिते तस्य लोपः यथा संख्यमनुदेशः समानां स्वरितेनाधिकारः अनुदात्तङित आत्मनेपदं भावकर्मणोः कर्तरि कर्मव्यतिहारे न गतिहिंसार्थेभ्यः इतरेतरान्योन्योपपदाच्च नेर्विषः परिव्यवेभ्यः क्रियः विपराभ्यां जेहे आङोदो नास्य विहरणे क्रीडोऽनुसम्परिभ्यश्च समवप्रविभ्यस्थः प्रकाशनस्थेयाख्ययोश्च उदोनूर्ध्वकर्मणि उपान्मन्त्रकरणे अकर्मकाच्च उद्विभ्यान्तपः आङोयमहनः समोगम्यृच्छिप्रच्छस्वरत्यर्तिश्रुविदिभ्यः निसमुपविभ्योह्वः स्पर्धायामाङः
गन्धनावक्षेपणसेवनसाहसिक्यप्रतियत्नप्रकथनोपयोगेषु कृञः अधेः प्रसहने वेशब्दकर्मणः अकर्मकाच्च सम्माननोत्सञ्जनाचार्यकरणज्ञानभृतिविगणनव्ययेषु नियः कर्तृस्थे च शरीरे कर्मणि वृत्तिसर्गतायनेषु क्रमः उपपराभ्याम् आङ् उद्गमने वेः पादविहरणे प्रोपाभ्यां समर्थाभ्याम् अनुपसर्गाद्वा अपह्नवेज्ञः अकर्मकाच्च सम्प्रतिभ्यामनाध्याने भासनोपसम्भाषाज्ञानयत्नविमत्युपमन्त्रणेषु वदः व्यक्तवाचां समुच्चारणे अनोरकर्मकात् विभाषा विप्रलापे अवाद्ग्रह समः प्रतिज्ञाने उदश्चरः सकर्मकात् समस्तृतीयायुक्तात् दानश्च साचेच्चतुर्थ्यर्थे उपाद्यमस्वकरणे ज्ञाश्रुस्मृदृशां सनः नानोर्ज्ञः प्रत्याङ्भ्यां श्रुवः शदेशितः म्रियतेर्लुङ्लिङोश्च पूर्ववत्सनः आं प्रत्ययवत्कृन्योऽनुप्रयोगस्य प्रोपाभ्यां युजेरयज्ञपात्रेषु समः क्ष्णुवः भुजो न वने णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने भीष्म्योर्हेतुभये गृधिवञ्च्योः प्रलम्भने लियः सम्माननशालीनीकरणयोश्च मिथ्योपपदात्कृन्योऽभ्यासे स्वरितनितः कर्तृभिप्राये क्रियाफले अपाद्वदः णिछश्च समुदाङ्भ्योऽयमो ग्रन्थे अनुपसर्गाजिज्ञः विभाषोपपदेन प्रतीयमाने शेषात्कर्तरि परस्मैपदम् अनुपराभ्यां कृञः अभिप्रत्यतिभ्यः क्षिपः प्राद्वहः परेर्मृषः व्याङ्परिभ्यो रमः उपाच्य विभाषाकर्मकात् बुधयुधनशजनेङ् पृद्रुसृभ्योणेः निगरणचलनार्थेभ्यश्च अणावकर्मकाच्चित्तवत्कर्तृकात् न पादं याङ्यमाङ्यस परिमुहरुचिनृतिवदवसः वाक्यशः द्युद्भ्यो लुङि वृद्भ्यस्य सनोः लुटि च क्लिपः इति पाणिनीयसूत्रपाठे प्रथमाध्यायस्य तृतीयः पादः। अथ चतुर्थः पादः आकडारादेका संज्ञा विप्रतिषेधे परं कार्यं यो स्त्रियाख्यौ नदी नेयङुवंस्थानावस्त्री वामी ङितिह्रस्वश्च शेषोऽघ्यसखि पतिः समास एव षष्ठीयुक्तश्छन्दसि वा ह्रस्वल्लघु संयोगे गुरु दीर्घञ्च यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेङ्गं सुप्तिङन्तं पदं नह्के सिति च स्वादिष्वसर्वनामस्थाने यचिभं तसौमत्वर्थे अयस्मयादीनि छन्दसि बहुषु बहुवचनं द्व्येकयोर्द्विवचनैकवचने कारके ध्रुवमपाये पादानं भीत्रार्थानां भयहेतुः पराजेरसोढः वारणार्थानामीप्सितः अन्तर्धौयेनादर्शनमिच्छति आख्यातोपयोगे जनिकर्तुः प्रकृतिः भुवः प्रभवः कर्मणायमभिप्रैति ससम्प्रदानं रुच्यर्थानां प्रीयमाणः श्लाघन्हुंस्थाशपां ङीप्स्यमानः धारेरुत्तमर्णः स्पृहेरीप्सितः क्रुधद्रुहेर्ष्यासूयार्थानां यं प्रतिकोपः क्रुधद्रुहोरुपसृष्टयोः कर्म राधीक्ष्योर्यस्य विप्रश्नः प्रत्याङ्भ्यां श्रुवः पूर्वस्य कर्ता अनुप्रतिगृणश्च साधकतमं करणं दिवः कर्म च परिक्रयणे सम्प्रदानमन्यतरस्याम् आधारोऽधिकरणम् अधिशिंस्थासां कर्म अभिनिविशश्च उपान्वध्याङ्वसः
कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अकथितं च गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामणिकर्तासणौ हृक्रोरन्यतरस्यां स्वतन्त्रः कर्ता तत्प्रयोजको हेतुश्च प्राग्रीश्वरान्निपाताः चादयो सत्त्वे प्रादयः उपसर्गाः क्रियायोगे गतिश्च ऊर्यादिच्विडाचश्च अनुकरणञ्चानिति परम् आदरानादरयोः सदसति भूषणेलम् अन्तरपरिग्रहे कणे मनसि श्रद्धा प्रतिघाते पुरोव्ययम् अस्तञ्च अच्छगत्यर्थवदेषु अदोनुपदेशे तिरोऽन्तर्धौ विभाषाकृञि उपाजेन्वाजे साक्षात् प्रभृतीनि च अनत्याधान उरसि मनसि मध्ये पदे निवचने च नित्यं हस्ते पाणावुपयमने प्राध्वं बन्धने जीविकोपनिषदावौपम्ये ते प्राग्धातोः छन्दसि परेऽपि व्यवहिताश्च कर्मप्रवचनीयाः अनुर्लक्षणे तृतीयार्थे हीने उपोधिके च अपपरिवर्जने आङ्मर्यादावचने लक्षणेत्थं भूताख्यानभागवीप्सासु प्रतिपर्यनवः अभिरभागे प्रतिनिधिप्रतिदानयोः अधिपरी अनर्थकौ सुः पूजायाम् अतिरतिक्रमणे च अपिः पदार्थसम्भावनान्वसर्गगर्हासमुच्चयेषु अधिरीश्वरे विभाषाकृञि लः परस्मैपदं तङानावात्मने पदं तिङस्त्रीणि त्रीणि प्रथममध्यमोत्तमाः तान्येकवचनद्विवचन बहुवचनान्येकशः सुपः विभक्तिश्च युष्मद्युपपदे समानाधिकरणे स्थानिन्यपि मध्यमः प्रहासे च मन्योपपदे मन्यतेरुत्तम एकवच्च अस्मद्युत्तमः शेषे प्रथमः परः सन्निकर्षः संहिता विरामोऽवसानम् इति पाणिनीयसूत्रपाठे प्रथमाध्यायस्य 4th पादः। राम राम।